नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम् लघुसिद्धान्तकौमुदीम्। गतकक्षायाम् अस्माभिः वस्तुतः सूत्राणि द्रष्टव्यानि सन्ति। सूत्रात् प्राक् तत्र द्विगुसमासः यदा अध्येतव्यः तस्मात् प्राक् कर्मधारयस्य ज्ञानम् अवश्यं भवेत्। तद् अनन्तरं यदि द्विगुः पठ्यते, यतोहि प्रकरणेषु लघुसिद्धान्तकौमुद्यां यदि क्रमं पश्यामः, भवन्तः पारायणम् इत्यादिकं सर्वं कुर्वन्ति इति मन्ये अहं। तत्र सर्वत्र प्रथमं प्रकरणम् अस्ति केवलसमासप्रकरणं। केवलसमासे विशेषता किमपि न, सामान्यं सूत्रं भवति सहसुपा। सहसुपा अनेन सूत्रेण एकं समर्थं सुबन्तपदम् अपरेण सुबन्तेन सह समर्थेन सुबन्तेन सह समस्यते। तत्तु सर्वत्रापि भवति, सर्वेषु समासेषु तदेव भवति, सामान्यनियमः। तस्य कृते विशेषः नाम किमपि नास्ति, विशेषसंज्ञा विनिर्मुक्तः केवलसमासः इति उच्यते। विशेषनाम किमपि नास्ति तस्य समासस्य कृते इति कृत्वा केवलसमासः अथवा सुप्सुपा समासः इति अपरेण शब्देन तस्य व्यवहारः क्रियते। प्रसिद्धम् उदाहरणं तस्य किं? भूतपूर्वः। पूर्वं भूतः, भूतपूर्वः, भूतपूर्वमन्त्री, भूतपूर्वः आचार्य, भूतपूर्वगुरुः इत्यादिकं, भूतपूर्वः प्राचार्य इत्यादिकं सर्वं तस्य उपयोगः कर्तुं शक्यते। तथा तस्मिन्नेव समासप्रकरणे केवलसमासे एव अस्माभिः एकं वार्तिकं पठितम्। इवेन सह विभक्त्यलोपश्च। नाम किम्? इव इति शब्देन सह सर्वदा केवलसमासः भवति। वैशिष्ट्यं किम् उच्यते? यदा यदा इव शब्देन सह समासः संजायते तत्र विभक्ति अलोपश्च, विभक्तिप्रत्ययानां लोपः न भवति इति वैशिष्ट्यम्। उदाहरणं किं? वागर्थौ इव अथवा वागर्थाविव इति प्रसिद्धम् उदाहरणं। नाम किम्? इव इति शब्दः वर्तते। वस्तुतः इव शब्देन सह वाक् च अर्थश्च इत्यत्र द्वन्द्वः, द्वन्द्वं कृत्वा समस्तपदमस्ति। अधुना वागर्थौ, अधुना वागर्थौ इति पदस्य इव पदेन सह केवलसमासः भवति। यदा कुत्रापि समासः भवति विभक्तिप्रत्ययानां लोपः भवेत्। सुपो धातु प्रातिपदिकयोः मीन्स व्हाट? औ प्रत्यय शुड डिसअपियर। वागर्थ plus au, it became vagarthau. So that au pratyaya should disappear, but there is a rule, there is a vartikara says vartikena uchyate. वार्तिकाराः वदन्ति इवेन समास विभक्त्यलोपश्च, इवेन समासो विभक्त्यलोपश्च इति। विभक्ति अलोपश्च, विभक्ति अलोपः भवति, विभक्तिप्रत्ययानां लोपः न भवति इति कृत्वा वागर्थौ इव इति एव अवशिष्यते। सन्धिकार्यं यदि करणीयं तत्र सन्धिकार्यं कर्तुं शक्यते। वाक्ये संहिता विवक्षाम् अपेक्षते। सो वाट एवर यू वांट टू पुट, यू कैन पुट लाइक वागर्थौ इव सेपरेट लाइक विदाउट सन्धि, or you can do vagartha viva. Kalidasa uses sandhi here. So this is called keval samas. Then we move to avyabhava samasa. In avyabhava prakaranam elaborately we had seen avyam vibhakti samipa samruddhi vriddhyartha bhavatya samprati shabda pradurvava paschat yathanupurvyo yoga padya sadrushya साकल्यांत वचनेषु इदं बृहत् सूत्रं प्रत्येकम् उदाहरणम् अस्माभिः अधीतम्। विभक्ति अर्थे, विभक्ति इति शब्दस्य कः अर्थः स्वीक्रियते अस्मिन् सूत्रे? का विभक्ति स्वीक्रियते विभक्ति शब्देन? प्रथमा द्वितीया तृतीया चतुर्थी पंचमी षष्ठी सप्तमी एतासु सप्तसु विभक्तिषु विभक्ति अव्ययं विभक्ति समीप इत्यस्मिन् सूत्रे विभक्ति इति शब्दस्य कः अर्थः? अथवा उदाहरणं स्मरन्ति वा? न स्मर्यते? ओके। अधिहरि इति लघुसिद्धान्तकौमुद्यां सूत्रं नाम उदाहरणं प्रदत्तम्। अधिहरि इत्यस्य कः अर्थः? वदन्तु अन्म्यूट् कृत्वा। यदि
हरि में हरि में हरौ इति तस्य अर्थः हरिविषयकं वैषयिक सप्तमी कर्तुं शक्या हरौ तथैव अध्यात्मं सप्तमी विभक्ति हाँ मया तदेव वक्तव्यमासीत् नाम पृष्टं मया यत् अव्ययं विभक्ति समीप समृद्धि विभक्ति समीप समृद्धि इमे षोडश अर्थाः सन्ति एतेषु शब्देषु विभक्ति इति शब्देन सर्वदा का विभक्ति स्वीकर्तव्या सप्तमी विभक्ति एव अत्र स्वीकर्तव्या न तु प्रथमा द्वितीया इत्यादिकम् अव्ययभावसमासे विभक्ति इति शब्देन सप्तमी स्वीक्रियते समीप समृद्धि वृद्धि इति एते शब्दाः सन्ति खलु प्रत्येकं शब्दस्य कृते तत्र अव्ययम् उपयुज्यते यथा समीपार्थे उप समृद्ध्यर्थे सु तस्य विस्तरेण अभ्यासः विहितः अधुना मया चिन्त्यते उदाहरणानि प्रष्टव्यानि भवन्तः विस्मृतवन्तः वा किम् अधीतम् अव्ययभावे बहु नाम तत्र प्रसिद्धा उक्ति लभते उक्ति एवं वर्तते अनभ्यासे विषम विद्या खलु तादृशी स्थितिः अत्र दृश्यते ओके अहं कानिचन उदाहरणानि पृच्छामि कालम् अनतिक्रम्य समस्तपदं वक्तव्यम् यथा कालम यथा कालम नगरात् बहिः नत्र अव्ययभावः भवेत् तत्पुरुषः अपि अधीतः इति कृत्वा अहं किमपि प्रष्टुम् अर्हामि खलु ओके नगर बहिः महोदय मया किम् उक्तमासीत् बहिर्नगरं नगरात् बहिः बहिर्नगरं चोरभयं विग्रहवाक्यं किम् चोरात् भयं सर्पबलिः सर्पाय बलि सर्पाय बलिः दूरगतः शितातीतपतितगतात्यस्ता प्राप्ता पन्नैः तत्र प्रथम शब्दः मया त्यक्तः जानबूझ के मैंने छोड़ दिया अभी आपको पहचानना है कि उनके साथ कौन सी विभक्ति द्वितीय तत्पुरुष द्वितीय तत्पुरुष हाँ विग्रहवाक्यं कथं दूरं दूरं अनन्तपदं किं भवति न जाने गतः दूरगतः दूरं गतः दूरं गतः दूरगतः लोकाश्रितः तत्रापि द्वितीया एव भवेत् खलु श्रित पतित गतित तद्वदेव एवं द्वितीया भवेत् भवेत् इति शब्देन तत्र निश्चयः नास्ति भवतु इति अस्तु तदेव आश्रित लोकं श्रित अपि तदेव श्रित अथवा आश्रितः अर्थः समानः चेत् सूत्रे तु आश्रित इति पदं नास्ति इति चेत् मया किम् उक्तम् आसीत् तत्पुरुषसमासस्य व्यधिकरण तत्पुरुषसमासस्य अन्ते मया पूर्वमेव उक्तं योगविभागः कर्तव्यः योगविभागेन ज्ञातव्यं सूत्रस्य विभागः कुर्वन्तु विभागः कथं करणीयं द्वितीयाश्रितातीतपतितगतात्यस्ता प्राप्ता पन्नैः एकमेव सूत्रमस्ति तत् सूत्रं द्वेधा विभक्तव्यं कथं द्वितीया समर्थेन सुबन्तेन समस्यते इति कृत्वा आश्रिते इति समर्थं पदमस्ति प्रयोगवशात् अत्र द्वितीया तत्पुरुषसमासः कर्तुं शक्यते एकः योगविभागः सञ्जातः अपरः कथं श्रितातीतपतितगतात्यस्ता प्राप्तापन्नैः समर्थं सुबन्तं समस्यते अथवा समर्थं सुबन्तं
श्रितातीतपतीतगतात्यस्ताप्राप्तापन्नैः सुबन्तैः समर्थ्यते समस्यते इति। अस्तु, अपरं वदामि। यथा कालम्, अस्य विग्रहवाक्यं कालम् अनतिक्रम्य कालं, कालम् अनतिक्रम्य हा, गृहं गृहं प्रतिगृहं प्रतिगृहं प्रतिकुरु, विघ्नानाम् अभावः, निर्विघ्नं आ, लोभं सम्प्रति न युज्यते। लोभः, क्षम्यतां, लोभः सम्प्रति न युज्यते। अस्य समस्तपदं किम्? एतादृशम् एकम् उदाहरणम् आसीत्, स्मर्यते वा? निद्रा सम्प्रति न युज्यते, तद्वत् लोभः क्रोधः इत्यादिकं कर्तुं शक्यते। न स्मर्यते? मनसि नायति महोदय, एवम्, क्षम्यताम्। भवतामस्तु, अन्येषां किं? सर्वेषाम् अस्माकं समानमेव स्थितिः। अतिनिद्रम् अतिनिद्रं, कापि कृता वा? अतिनिद्रं, तद्वत् अतिलोभं। पश्यन्तु अत्र कथम् अर्थव्यत्यासो भवति। अतिलोभः इति शब्देन अधिकः, अत्याधिकः लोभः इति अपि एकः अर्थः। अतिलोभं नाम अधुना सम्प्रति लोभः न प्रयुज्यते, लोभः न युज्यते, लोभः सम्प्रति न युज्यते इति अस्ति। लोकानां समृद्धिः, समृद्धि इत्यस्मिन् अर्थे किं प्रयुज्यते? असमृद्धि वदन्तु उदाहरणम्, अपरम् उदाहरणं किम् अस्य? यत् वार्तिकारेण वृत्तिकारेण यत् प्रदत्तं तत् लघुसिद्धान्तकौमुद्यां, समृद्धि इत्यस्मिन् अर्थे किं प्रयुज्यते? उदाहरणं किं दीयते? सुमद्रं, मद्राणां समृद्धिः सुमद्रं, तद्वत् मया किं पृष्टं? लोकानां समृद्धिः। सुलोकं साधु। Can we say the treasury is also sorry, I'm coming in the middle and saying something, like you are telling in the Raghuvamsha, the treasury also increased. Vruddhi. वृद्धि. Here वृद्धि doesn't mean increase. वृद्धि इत्यस्य समृद्धेः अभावः वृद्धि इति शब्देन कथ्यते. Lack of समृद्धि is called vruddhi. Vruddhi is different and vruddhi is different. Please understand those both words. Okay. Can you say it one more time? Vruddhi and vruddhi. Va plus ru is right. Vruddhi, and that means if something is increasing, growth, or something is increasing. And va plus ya plus ru, that is called vruddhi. Means what? The power of samruddhi is called vruddhi. Vruddhi. Both sound similar. Here we should be little bit careful. Another udaharanam. Adhishastram. Adhishastram. विग्रहवाक्यं किं भविष्यति? अध्यात्मम्, अधिशास्त्रम् अथवा अधिहरि. Whenever you see adhi word before subanta, not tiganta, that is called avyay. सप्तमी विभक्ति भवेत् तत्र. कथं? शास्त्रे. अधिशास्त्रम् उक्तम् अस्ति इति वदामः खलु. अधिशास्त्रम् उक्तम् अस्ति मीन्स व्हाट?
इट इज सेड इन शास्त्र. शास्त्रे उक्तमस्ति इति. इति अर्थः. अधिशास्त्रम् उक्तम्, आचार्यैः अधिशास्त्रम् उक्तम् मीन्स व्हाट, आचार्याः शास्त्रे एवं प्रतिपादितवन्तः इति अर्थः. साधु. अन्यत् बालिकां प्रति किंचित विचारः कर्तव्यः. वदन्तु. यथा दिनं प्रतिपालिका. ओके, व्हाट अबाउट अदर्स? व्हाट डू यू से? बालिका होता बालिका ना, टू बालिका, प्रति बालिका, फिर प्रति है और प्रति बालिकाम, राइट? हाउ मेनी ऑफ आर एग्री विथ सर? प्रति बालिकाम, करेक्ट. There is a one rule. Whenever the word in away bhava, whenever you find a word, and if it is a dirgha, sorry, I have to change little bit. यदि अव्ययी भाव समासे, अयम नियमः स्मर्तव्यः. अव्ययी भाव समासे यदि दीर्घ पदान्तः कश्चन शब्दः लभते, तस्य रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रेण रस्वादेशः भवति. मक्षिकानाम् अभावः इत्यस्मिन् अर्थे निर्मक्षिका इष्यते. अनन्तरम् अनेन सूत्रेण किं भवति? रस्वो नपुंसके प्रातिपदिकस्य रस्वं भवति चेत् किम् अवशिष्यते? निर्मक्षिक. ततः पुनः स्वादि उत्पत्ति भवति. तत्र सु इति उत्पद्यते. तस्य सु इत्यस्य स्थाने किं भवति? अमादेशः भवति. नव्ये भागात् अतोम्त्व पंचम्याः. अनेन सूत्रेण अमादेशः भवति. अमादेशो कृत्वा रूपं किं लभते? निर्मक्षिकम्. सेम वे बालिकां निर्बालिकम्. निर्बालिकम्, राइट? ओके. निर्मलम् अस्य को अर्थ? मलस्य अभावः. अपरं प्रसिद्धम् उदाहरणं किं दीयते कौमुद्याम्? निर्मक्षिकम्. मक्षिकानाम् अभावः निर्मक्षिकम् इति. प्रतिवृक्षम् इत्यस्य कः? वृक्षं प्रति. समीचीनम्. उपायानाम् अभावः यथा मक्षिकानाम् अभावः निरुपायम्. दोषाणाम् अभावः निर्दोषं हि समं ब्रह्म इति गीतायाम् आयाति खलु. अस्तु, मया गतकक्षायामपि पृष्टं कदाचित्. मद्राणां समृद्धिः सुमद्रं, भारतीयानां समृद्धिः सुभारतीयम् अथवा भारतस्य समृद्धिः सुभारतम्. एवं कालम् अनतिक्रम्य यथा काला रघुवंशे आयाति खलु. यथा कालात् न कालं भवति खलु. यथा कालं, यथा न, तत्र श्लोकः एवम् अस्ति. यथा विधि हुताग्नीनां यथा कामार्चितार्थिनां यथा कामम् इति. यथा कालं यथा कामम् अनतिक्रम्य यथा कालम् अनतिक्रम्य यथा कालं यथा मतिम् अनतिक्रम्य शक्तिम् अनतिक्रम्य यथा शास्त्रम्. क्या पूछा? यथा शास्त्रम्.
वदन्तु विग्रहवाक्यं। शास्त्रम् अनतिक्रम्य हाँ, नाम किम् अनतिक्रम्य उल्लङ्घनं न कृत्वा अनुल्लङ्घ्य इति अर्थः। नाम किं शास्त्रम् अनुसृत्य इति तस्य अर्थः भवति। आचार्याः भगवत्पूज्यपादाः सर्वदा यथाशास्त्रं वदन्ति, यथा श्रुति वदन्ति, श्रुतिम् अनतिक्रम्य, यथा वेदं वदन्ति। नाम किं वेदम् अनतिक्रम्य वेदस्य उल्लङ्घनं न कृत्वा अनुल्लङ्घ्य। अस्तु, विष्णोः पश्चात् अनुविष्णु अनुविष्णुः इति भवति वा अनुविष्णु इति भवति? न अनुविष्णु ह्रस्व उकारान्त। ह्रस्व उकारान्त। कस्मात् अत्र विसर्ग इत्यादिकं कस्मात् न अत्र नपुंसक भवेत् खलु, अत्र अव्ययीभाव समासे। अव्ययीभावश्च इति सूत्रेण अव्ययीभावे यानि यानि उदाहरणानि आयान्ति तानि सर्वाण्यपि नपुंसकत्वं प्राप्नुवन्ति। अव्ययीभावश्च अनेन नपुंसकत्वं तत्र आयाति। नपुंसकत्वं यदा भवति तदा नपुंसके अपि सुबन्तप्रत्ययाः आयान्ति, किन्तु अव्ययात् आप्सुपः अव्ययत्वात् आबन्तप्रत्ययानां नाम स्त्री प्रत्ययानां तथा सुबन्तानां लोपः भवति इति अर्थः। अस्तु, एतत् सर्वम् अव्ययीभावसमासे अस्माभिः अधीतं। तत्पुरुषे किम् उच्यते? प्रथमा तत्पुरुषः इति एकः समासः। तस्य अपि रेयर एग्जाम्पल्स् विल् सी, लैक् पूर्वं कायस्य पूर्वकायः, उत्तरं कायस्य उत्तरकायः। तथा द्वितीया शतादित अभूत्। तृतीयान्तं किमपि साधयामः। पितृतुल्यः, पितृसमः, पित्रासमः, पित्रासमः, पितृसमः। अज्ञानकलहः, अज्ञानकलहः। पुनः एकवारं वदतु महोदय, न श्रुतम्। अज्ञानकलहः इति समस्तपदम्। अज्ञानेन कलह, तृतीया विभक्ति, तृतीया तत्पुरुष। साधु। भिन्नः, छिन्नः, भिन्नः, नखैर्भिन्नः, नखभिन्नः खलु। बाणच्छिन्नः, बाणैः छिन्नः, बाणेन छिन्नः। उभयतः साधु। बाणेन अपि कर्तुं शक्यं, बाणैः अपि कर्तुं शक्यं। मया गतकक्षायाम् एकः नियमः प्रतिपादितः अस्मिन् विषये एव, षष्ठीविषये मया प्रतिपादितम्। षष्ठीतत्पुरुषसमासे किं भवति? मत् तथा त्वत् इति आदेशाः भवन्ति। मत् इति आदेशः कस्य कृते? एकवचने यदि कश्चन प्रयोगः कृतः वर्तते। मम गृहम् इति विग्रहवाक्यम्। अस्य मूलप्रातिपदिकं किं? मम इत्यस्य अस्मत् खलु। तं शब्दं यदि चालयामः, अहम्, आवां, वयम् इत्यादिकं सर्वं भवति। यदि षष्ठीमध्ये मम इति पदमस्ति, समस्तपदं करणीयमस्ति चेत् अस्मत् इत्यस्य स्थाने सर्वदा एकवचने मत् इति आदेशः भवति। युष्मत् शब्दस्य स्थाने त्वत् इति आदेशः भवति। उदाहरणं साधयामः अथवा रचयामः। नूतनम् उदाहरणं भवन्तः वदन्तु। एकम् उदाहरणं विग्रहम्। मद्गृहं, हाँ, मद्गृहं, हाँ, विग्रहवाक्यं मम गृहं। अन्यैः अपि वक्तव्यम्। एवमेव अभ्यासः क्रियते चेत् कदाचित् समासः ज्ञातुम् अर्हाः वयम्। त्वत्, मत् अथवा तव, मम इति विग्रहवाक्यं साधयन्तु, अनन्तरं समस्तपदं योजयन्तु। त्वन्नाम, त्वन्नाम, तव नाम, त्वन्नाम, तव नाम, त्वन्नाम किं मीन्स् वाट्? तव नाम किं? तव इत्यस्य स्थाने त्वत् इति आदेशः कृतः। आदेशात् परं यदि सन्धिकार्यम् आवश्यकं भवति, समासे तु नित्यं विग्रह संहिता भवति। संहितैकपदे नित्या, नित्या धातूपसर्गयोः
समासे नित्या समासे वाक्ये तु विवक्षाम् अपेक्षते। अत्र तु वाक्यं न, त्वन्नाम इति वाक्यं नास्ति इति कृत्वा तत्र सन्धिकार्यम् अवश्यमेव कर्तव्यं। त्वत् नाम इति कदापि लेखितुं न शक्यते। त्वत् इति पदं भिन्नं, नाम इति पदं भिन्नं कदापि न लेखितुं शक्यते, स्मर्तव्यम्। हाँ, तव नाम इति लेखितुं शक्यते, किन्तु त्वत् नाम इति भिन्नं भिन्नं न, त्वन्नाम इत्येवं लेखनीयम्। Can I say like tasmat phalam, tat phalam? हाँ, शक्यते खलु। तस्मात् फलं, तस्मात् वृक्षात् आगतं यत् फलमस्ति तत् फलम्। तस्मात् इत्यस्य कः अर्थः तद् भवत्या स्मर्तव्यं। हाँ, तस्मात् इत्यस्य वृक्षात् फलम् इति यदि आशयः चेत् तत् फलम् इति। अन्ये वदन्तु, त्वत् मत् इत्यस्य किमपि वदन्तु। मत् पुस्तकं, हाँ, मम पुस्तकं, मत् पुस्तकम्। एकवचने एव अयं नियमः। हाँ, सर्वदा मद्भक्त। हाँ, नाम किं? तस्य विग्रहवाक्यं किम्? मम भक्त। मम भक्तः मद्भक्तः। एकवचने एव मत् अथवा त्वत् आदेशः। बहुवचने चेत् किं कर्तव्यं? मूल यत् प्रातिपदिकं तदेव प्रयोक्तव्यम्। उदाहरणं वदन्तु। बहुवचने तु कथं भवति? मूलप्रातिपदिकस्य अस्मद्, युष्मद् इत्येषां शब्दानां प्रयोगः साक्षात्। अस्मद् गृहं। हाँ, विग्रहवाक्यम् अस्माकं गृहं। हाँ, अस्माकं गृहम्, अस्मत् गृहम्। मम इत्यस्य बहुवचनम् अस्माकं, तव इत्यस्य बहुवचनं युष्माकं। वदन्तु, वाक्यानि वदन्तु। अरे 10 निमेषाः एव अवशिष्टाः, किं जायते? अस्तु, वदन्तु, एवमेव साधयन्तु। सूत्राणि अनन्तरं पश्यामः। अस्मत् सैन्यम्, अस्मत् सैन्यं। विग्रहवाक्यम् अस्माकं सैन्यम्, अस्माकं सैन्यं। युष्मत् इत्यस्य प्रयोगं कुर्वन्तु। युष्मद् गृहाणि। तत्र विग्रहवाक्यं युष्माकं गृहाणि। युष्माकं बहुवचने। युष्माकं गृहम्। अस्मद्विजय, अस्मद्विजयम्, अस्मद्विजयः। अस्माकं विजय। अस्मद्विजयः, अस्माकं विजयः। साधु। अपरं किमपि वदामि अधुना। भवन्तः कः समासः, समासप्रकारः अवगच्छन्तु। तत्पुरुषो वा अन्यत् किमपि। तत्पुरुषः एव जातः इति कृत्वा तस्य उदाहरणानि वदामि। मुद्रिका सुवर्णम्। सुवर्णमुद्रिका। मुद्रिका सुवर्णम्। चतुर्थी तत्पुरुष सुवर्णाय मुद्रिका। सुवर्णाय मुद्रिका न न न न न न न प्रकृति सुवर्णस्य मुद्रिका। सुवर्णस्य मुद्रिका। षष्ठी तत्पुरुष। मया पृष्टं मुद्रिका सुवर्णं, न तु सुवर्णमुद्रिकम्। मुद्रिकायै सुवर्णं भवेत् वा अत्र? मुद्रिकायै सुवर्णं, प्रकृतिविकृतिभावः। तदर्थं चतुर्थी तदर्थार्थबलिहित सुखरक्षितैः। तत्र तदर्थ इति शब्दस्य कः अर्थः? प्रकृतिविकृति। प्रकृतिविकृति, cause and effect. Cause is suvarnam, effect is mudrika, isn't it? So कस्यै नाम कस्यै सुवर्णं वर्तते? मुद्रिकायै सुवर्णं संगृहीतं मया इति वक्तुं शक्यते। मुद्रिका सुवर्णम् अस्ति मम सकाशे। वस्तुतः नास्ति, वदामि उदाहरणानि। मुद्रिका सुवर्णम्। अपरम् उदाहरणम्। युपदारु। हाँ, यूपदारु इति प्रसिद्धं। यूपायदारु, यूपदारु सामान्यं। हाँ, तत्तु प्रसिद्धं। तत् कृत्वा एव अन्यत् सर्वं। सुवर्णाङ्गुली। अत्र तु भूतबलि, हाँ, भूतबलि, भूताय बलिः, भूतबलिः। तत्र तदर्थ, बलि
तदर्थार्थ बलि हित सुख रक्षितैः बलि हित सुख इत्यादि शब्दैः सह चतुर्थी तत्पुरुषो भवति देश हितं राष्ट्रहित राष्ट्राय हितं राष्ट्रहितं देशाय हितं देशहितं इति अयं चतुर्थी अभूत् पंचम्याः कृते क्रियते वा चोराद् भयम् पंचमेन इति सूत्रं भय इति शब्देन भीतः भीः भीतिः त्राणः अपेतः रक्षितः इमे शब्दाः पतितः इमे शब्दाः अपि स्वीकर्तव्याः उदाहरणं किं पर्वतपतितः नाम किं पर्वतात् पतितः पर्वतात् पतितः वस्तुतः अत्र पुनः प्रश्नः भवेत् द्वितीया मध्ये किं द्वितीया श्रितातीत पतित गतात्यस्ता प्राप्ता पन्नैः पर्वतं पतितमिति कर्तुं शक्यते वा न शक्यते खलु पर्वतं कूपं पतितं शक्यते कूपमध्ये यः पतितः पर्वतमध्ये पतितः कर्तुं शक्यते किन्तु पर्वतात् पतितः तथापि साधु वर्तते पर्वतात् पतितः अयं पुरुषः व्यसनात् मुक्तः व्यसनमुक्त व्यसनमुक्तः मृत्युभयः मृत्योः भयः मृत्योः भयः मृत्योः भीतिः वागर्थ प्रतिपत्तये वागर्थ प्रतिपत्तिः वागर्थाय प्रतिपत्ति वागर्थाय प्रतिपत्ति वा षष्ठी कर्तुं शक्यते वागर्थौ हाँ तस्य द्विवचनं कर्तव्यं षष्ठी द्विवचनं किं भवति षष्ठी द्विवचनं वागर्थयोः प्रतिपत्तिः वाक्च अर्थश्च वागर्थौ तयोः प्रतिपत्तिः वागर्थयोः प्रतिपत्तिः प्रतिपत्तिः ज्ञानं वाक् इत्यस्यापि ज्ञानं अर्थ इत्यस्यापि ज्ञानं भवेत् इति कृत्वा कालिदासः लिखति हाँ अधुना इतोपि समाजशत्रुः षष्ठी समाजस्य शत्रुः समाजस्य शत्रुः समाजशत्रुः पदलालित्यं पदानां लालित्यं पदस्य लालितम् अथवा पदानां पदानाम् इति बहुवचनं यदि भवति चेत् इतोपि वरं यतोहि एकपदे तु लालित्यं तथा लालित्यं न दृश्यते बहूनां पदानां लालित्यं भवेत् खलु पदानां लालित्यं पदलालित्यं Sorry, I have to ask, what is padalalityam mean? Anybody want to explain padalalityam means? The beauty of a pada, I think. This Lalityam means beauty only. Beauty of padam or padads. Okay. Okay. सप्तमी विषये किञ्चित् वस्तुतः तथा न वक्तव्यं भवद्भिः एव अवगन्तव्यं किं सूत्रं सप्तमी शौण्डैः शौण्ड इत्यादि शब्दस्य कः शौण्ड इति शब्दस्य कः अर्थः विद्वान् एक्सपर्ट विद्वान् पंडितः कुशलः निपुणः धूर्तः इति इत्यादिकं सर्वं स्वीक्रियते शौण्ड इति शब्देन शौण्डादि कश्चन गणः वर्तते तस्मिन् गणे इमे सर्वे शब्दाः आयान्ति एते सर्वेपि शब्दाः तत्र भवन्ति एक्सपर्ट इति अर्थः भवति पॉजिटिव वे नेगेटिव वे बोथ वे धूर्तः कितवः तथा शौण्ड इत्येषाम् अर्थः एक्सपर्ट but it is taken as in negative way aksha shaundah means what one who is expert in playing dice shakunihi aksha shaundah shakunihi aksheshu shaundah he is an expert but not taken as positive way but panditah shastra panditah means what शास्त्रे निपुणः वा पंडितः शास्त्रेषु निपुणः शास्त्र निपुणः गान प्रवीणः
गा गाने प्रवीणः कर्मणि पुनः कर्मणि निपुणः एव कर्मणि निपुणः मया चिन्तितं कर्मे इति कदाचित् वदिष्यन्ति इति कर्मणि निपुणः अस्तु अयं समासप्रकारः तत्पुरुषः तत्पुरुषे अस्माभिः एतावता किम् अधीतं व्यधिकरणतत्पुरुषः अधीतः व्यधिकरण इत्यस्य कः अर्थः प्रथमं पूर्वपदं यद्भवति तद् भिन्नासु भिन्नासु विभक्तिषु भवति प्रथमा द्वितीया तृतीया चतुर्थी यत्किमपि भवितुम् अर्हति द्वितीया मध्ये उत्तरपदे कदाचित् प्रथमा एव साक्षात् भवति निपुणः कुशलः इत्यादिकं सर्वत्र शितः पतितः इति कृत्वा पूर्वपदं भिन्नायां विभक्तौ उत्तरपदं भिन्नायां विभक्तौ इति कृत्वा व्यधिकरण तत्पुरुषः अधीतः अधुना अपरः यः प्रकारः स समानाधिकरणः समानाधिकरणस्य कृते अपरं नाम दीयते कर्मधारयः तत्पुरुषस्य भेदः एव किन्तु कर्मधारय किं किं तत्र ध्यातव्यं कर्मधारय मध्ये विशेषण विशेष्य इति तत्र एव अधुना निमेषमेकः एव अवशिष्टः किं करोमि अग्रिमवारे साक्षात् अग्रिम महोदय मम एक प्रश्नस्य उत्तरं कृपया ददातु वदन्तु वदन्तु यथा वयं द्विगु कुर्मः वा समाहार कुर्मः तदा दासी दासम् इति एकं पदं वयं जानीमः खलु तत्र दासदासी कर्तुं शक्नुमः वा दासदासी अपि शक्यते दासी दासी परन्तु अत्र ह्रस्व नपुंसकं नपुंसकत्वं प्राप्नोति खलु तत्र तर्हि दासी तस्य ह्रस्व किं भवति वारिशब्दवत् भवति वा अधुना निमेषं समाप्तिं किं कुर्वन्तु पुनः एकवारं मीटिंग जॉइन कुर्वन्तु दैट डिस्क्रिप्शन इट इज गिवन इन डिस्क्रिप्शन बॉक्स लिंक इज गिवन इन डिस्क्रिप्शन बॉक्स वी विल डिस्कस रिगार्डिंग द सेम